नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। सा मे वाग्देवता निवसतु वदने सर्वदा सुप्रसन्ना। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना। अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अजामेकां लोहितशुक्लकृष्णां बह्वी प्रजा सृजमानां नमामः। अजायेतां जुषमाणां भजन्ते जहत्येनां भुक्तभोगान् नुमस्तान्। कपिलाय नमस्तस्मै येनाविद्यो दधौ जगति मग्ने कारुण्यात् सांख्यमयी नौरिव विहिता प्रतरणाय। सनकश्च सनन्दश्च तृतीयश्च सनातनः कपिलश्चासुरिश्चैव वोढुः पञ्चशिखस्तथा सप्तैते ब्रह्मणपुत्राः सप्त प्रोक्ता महर्षयः। कपिलाय महामुनये मुनये शिष्याय तस्य चासुरये पंचशिखाय तथेश्वर कृष्णाय ते नमस्यामः। ओम नमः कपिलादिभ्यः सांख्य संप्रदाय कर्तृभ्य ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ दृष्टे सा पार्था चेन्नैकान्तात्यन्ततो भावात्। एतावता प्रत्यय सर्गस्य विस्तरेण विवरणात् परं भौतिक सर्गस्य भेदाः उच्यन्ते स्म। भौतिक सर्गस्य दैव मानुष तैर्यग्योन भेदेन त्रिधा विभागः उक्तः। तत्र वर्गीकरणं विशेषीकरणम् इति विषयेपि चर्चा आसीत्। सामान्यतः प्रपंचस्य ज्ञानार्थं प्रपंचस्य विशेष ज्ञानार्थं विशेषीकरणम् अपेक्षितम्। प्रपंचस्य मूल तत्त्वस्य ज्ञानार्थं वर्गीकरणं क्रियते। सर्वत्रापि शास्त्रेषु इयमेव व्यवस्था। आधुनिकादि विज्ञानादि शास्त्रेषु अपि एवमेव प्रवृत्तिः। तत्रापि देवयोनिषु अष्टौ प्रकाराः उक्ताः। अष्टविकल्पो दैवः। तत्र ब्रह्म प्राजापत्य ऐन्द्र पैत्र गान्धर्व याक्ष राक्षस पैशाच सर्गाः उक्ताः। तन्मध्ये प्रायः ब्रह्म ये जीवाः सन्ति अथवा ब्रह्म देवाः सन्ति तेषाम् ऊर्ध्वस्थितलोकत्रये स्थितिः उच्यते। जनर्लोकः तपोलोकः सत्यलोकः एतेषु त्रिषु एतस्य तत्र तत्र शास्त्रेषु साधकादीनां ग्रन्थेषु तस्य वर्णनादिकं लभ्यते। सत्यलोके जनर्लोके सत्यं जनलोके तपोलोके सत्यलोके च ब्रह्म देवाः वसन्ति। महर्लोके प्राजापत्य देवानां वासः इति उच्यते। स्वरलोके ऐन्द्रदेवानां वासः।
भुवर्लोके पितृदेवानां वासः। अन्येषां तलातल पातालादिषु रसातलादिषु एव प्रायः अन्ये तिष्ठन्ति। तैर्यग्योनाः आधिक्येन भूलोके, मानुषा अपि भूलोके एव वसन्ति। केषाञ्चन तैर्यग्योनानाम् अन्यत्र पातालादिलोकेषु अपि जन्म भवितुम् अर्हति। तेषाम् ऊर्ध्वलोकाः सत्त्वविशालाः, चैतन्यस्य उत्कर्षापकर्षभेदेन अयं भेदः क्रियते पुनः। तत्र सुखमेव अधिकम्। ब्रह्मादिस्तम्भपर्यन्तः रजो विशालः भूलोके वर्तते। एतेषु त्रिषु लोकेषु वर्तन्ते। रजो विशालः भूलोकः, तत्र मनुष्यादयः एव तिष्ठन्ति। अस्मिन् विषये इतोपि किञ्चित् विस्तृततया वर्णनं योगसूत्रस्य व्यासभाष्ये तस्य टीकादिषु वर्तते। तत्र भुवनज्ञानं सूर्ये संयमात् इति यत् सूत्रमस्ति, योगसूत्रस्य तृतीयपादे विभूतिपादे प्रायः 26 सूत्रं 26, तत्र सूत्रस्य भाष्यादिषु व्याख्यानादिषु तत्त्ववैशारद्यां योगवार्तिके अन्यत्र प्राणिषु विविधलोकसंस्थितिः प्राणिनां कथम् इत्यादि तत्र वर्णितमस्ति। एवं अस्य सर्गस्य तन्नाम भौतिकसर्गः अपि च प्रत्ययसर्गः यः वर्तते, तस्य सर्गस्य विशेषतः भौतिकसर्गस्य तु भोगार्थमपि उपयोगः, अपवर्गे अपि तस्य उपयोगः परोक्षतः भवति। यतः संपूर्णः अयं संसारः अथवा संपूर्णः सर्गः सृष्टिः दुःखमयी अस्ति। सृष्टेः दुःखमयत्वम् अवलोक्य संसारं प्रति वैराग्यं जायते। तद् वैराग्यम् अपवर्गस्य साधनं भवति। तच्च दुःखं संपूर्ण रूपेण जीवने यस्य किमपि दुःखं न प्राप्तं तादृशोऽपि जनः यदि भवति, तस्यापि जरामरणकृतं दुःखं तु भवत्येव। इदानीं कश्चिदस्ति, सः जन्मनः तस्य कदापि रोगः न जातः, कदापि तेन आधिभौतिक आधिदैविक दुःखेन सह न पीडितः, रोगादिकमपि न जातम्, इच्छायाः विघातोऽपि न जातः, अत्यन्तं धनिकः, यदिष्टं तत्तेन प्राप्तं, तादृशः जनः चेदपि जरामरणकृतं दुःखं तु तस्य निश्चितं भवति, सर्वस्य भविष्यति। तत् जरामरणकृतं दुःखं पुरुषस्य इति उच्यते। जरामरणकृतं दुःखं प्राप्नोति चेतनः पुरुषः इति उक्तम्। कथं न लिंगस्य अविनिवृत्तेः, यतः सत्वपुरुषान्यता ख्यातिः न जाता। विनिवृत्तिर्नाम विवेक ज्ञानम, विवेक ख्यातिः, व्यक्ताव्यक्तज्ञ विज्ञानम। लिंगात अहम आत्मा भिन्नः व्यतिरिक्तः इति ज्ञानं नास्ति इति कृत्वा एतद् दुःखं चेतनस्य पुरुषस्य भवति।
कियत्पर्यन्तं भवति आविनिवृत्तेः यावत्पर्यन्तम् इदं विवेकज्ञानं न जायते व्यक्ताव्यक्तज्ञविज्ञानं न जायते तावत्पर्यन्तम् इदं दुःखम्। एतत् दुःखं कथं भवति इत्युक्ते इदानीं केनचित् विषयेण यदि मया दुःखं प्राप्तं भवति यत्किमपि अस्ति इदानीं कश्चित् कीटः अस्ति इत्येव चिन्त्यते स कीटः मां दष्टवान् सकृत् कीटस्य दंशनं प्राप्य ततः परं मया तस्मिन् कीटे भयं भविष्यति। सकृत् कुतश्चित् वस्तुनः यदि दुःखं प्राप्तं स्यात् तर्हि तत् सजातीय पदार्थात् ततः परं भयं निश्चितं जायते। एवंच अस्माभिः मृत्युयन्त्रणा मृत्युस्तु पुनः पुनः संसरणम् अस्ति खलु सूक्ष्म शरीरस्य उपात्तोपात्त देह ग्रहणम् उपात्तोपात्त देह त्याग पुरस्सरं नवीन देह ग्रहणम् अस्ति। एवं उपात्तस्य देहस्य त्यागः पुनः पुनः क्रियते इति कृत्वा तद्गतं यद् भयमस्ति तद् भयम् अस्माकं संस्कार रूपेण तिष्ठति। पूर्वजन्मनि यादृशानि ज्ञानानि अस्माभिः संचीयन्ते तानि ज्ञानानि अग्रे मृत्योः परम् अपरस्मिन् जन्मनि यथावत् न तिष्ठति इति न तिष्ठन्ति इति तु सत्यम्। इदानीं मया सांख्यं पठितं पुनरपि यदि जन्म भवति तर्हि तस्मिन् जन्मनि सांख्यशास्त्रं यद् मया अधीतं तस्य ज्ञानं तिष्ठति वा न वा इति निश्चयो नास्ति। न तिष्ठति इत्येव गन्तव्यं, न तिष्ठति। किन्तु केचन केषाञ्चन विषयाणां ज्ञानं तिष्ठति यथा मृत्युभयम् मृत्युविषयकं ज्ञानं तिष्ठति। मृत्युः यन्त्रणादायकमस्ति दुःखप्रदमस्ति इति ज्ञानम्। अतः जातमात्रस्य प्राणिनः अत्यन्तं लघुः कीटो वा भवतु अत्यन्तं बुद्धिमान् मनुष्यो वा भवतु अत्यन्तं बृहदाकारकः पशुः वा भवतु मृत्युविषयका विषयिणी भीतिः सर्वस्य वर्तते। तदेव अभिनिवेशः अथवा अन्धतामिश्रः इति उच्यते। किमर्थम् इयं भीतिः मृत्युविषयिणी भीतिः कुतः जायते? यतः तद्दुःखं पूर्वम् अस्माभिः अनुभूतमस्ति, व्याप्त्या एव सिद्ध्यति। अतः इदानीं यदुक्तं लिंगस्य अविनिवृत्तेः दुःखं स्वभावेन एतद् जरामरणकृतं दुःखं केनचित् बोधितमिति वा नास्ति। स्वभावेन एतद् जरामरणकृतं दुःखं चेतनस्य पुरुषस्य संजायते। चेतनः पुरुषः यद्यपि दुःखी न भवेत् किन्तु प्रकृति संसर्गवशात् प्रकृतेः दुःखम् आत्मनः इति अभिमन्यमानः सः दुःखित इव भवति। अतः स्वभावेन इदं दुःखम् इति उच्यते। एवञ्च अयं यः सर्गः या सृष्टिः सा सृष्टिः वस्तुतः प्रकृतिकृतः वर्तते।
महदादि विशेष भूत पर्यन्तः यः सर्गः सः प्रकृतिकृत एव प्रतिपुरुष विमोक्षार्थं प्रवर्तते। एवंच पुरुषस्य विमोक्ष रूप परार्थः एव प्रकृतेः स्वार्थः तदेव पुरस्कृत्य आरंभः नाम सृष्टिः संभवति। अनया कारिकया इदम् उच्यते प्रकृति कृत एव सर्गः ईश्वरादि कृतो नास्ति। ब्रह्म एव सर्वस्याः सृष्टेः उपादान कारणमिति उच्यते। उपादानस्य तु परिणामः भवति। ब्रह्मणः परिणामः अङ्गीकर्तुमेव न शक्यते। चितिशक्तिः चेतना या वर्तते तस्याः चेतनायाः तस्याः चितिशक्तेः परिणामः नैव सम्भवति। तस्मात् ब्रह्मैव उपादान कारणमिति अङ्गीकर्तुं न शक्यते। अस्तु तर्हि प्रकृतिम् अधिष्ठाय ईश्वरः सृजति इति उच्यते, तथापि वक्तुं न शक्यते। यतः ईश्वरः इति यः उच्यते स ईश्वरः वस्तुतः अकर्ता मध्यस्थः द्रष्टा पुरुषः खलु। अतः प्रकृतेरेव अयं परिणामः। कियत्पर्यन्तं प्रकृतिः परिणमते यावत्पर्यन्तं पुरुषः प्रकृत्यपेक्षया आत्मानं भिन्नत्वेन न जानाति। यः पुरुषः ज्ञातवान् अहं प्रकृति विकृतिभ्यो भिन्नः नित्यशुद्ध बुद्धमुक्त स्वभावः पुरुषः, अविप्लवा विवेक ख्यातिः, शुद्ध वासना कर्म संस्कार विपाकाशयादि रहितं विवेक व्यक्त व्यक्त ज्ञ विज्ञानं जातं यस्य तस्य पुरुषस्य कृते प्रकृतिः पुनः न सृजति न प्रवर्तते सर्जने। यथा इदानीं कश्चित् स्नानार्थं नदीं प्रति गच्छति। स्नानं समाप्तं चेत् पुनः नदीं प्रति तु न गच्छति। तथैव पुरुषस्य विमोक्षार्थं प्रकृतेः प्रवृत्तिः। पुरुषस्य मोक्षः जातश्चेत् कैवल्यं प्राप्तं चेत् पुनः पुरुषस्य तत्र प्रकृतेः तत्र पुनः प्रवृत्तिर्न स्यात्। एतदुक्तम् इत्यतः एव इतोपि क्लेशः सम्भवति। यतः प्रकृतिकृत एव अयं सर्गः प्रकृतेरेव परिणामः इति चेत् प्रकृतिः तु जडा वर्तते, प्रधानं जडमस्ति। तस्य जडस्य इदं ज्ञानं कथं भवेत्? जडस्य प्रवृत्तिर्वा कथं भवेत्? अतएव ईश्वराधिष्ठिता प्रकृतिः सृजति इति उच्यते अन्यैः। अथवा तत्र अद्वैत वेदान्ते अपि अज्ञान समष्ट्युपहित चैतन्यस्य ईश्वरः इति संज्ञा क्रियते। एवं अज्ञान समष्ट्युपहितस्य चैतन्यस्य ईश्वरत्वेन तस्माद् ईश्वरादेव सृष्टिः विकसति इति उच्यते।
सांख्याः तदेव कथयन्ति अन्ततो गत्वा साक्षात् ब्रह्म एव सृष्टुं सृजति इति तु न उच्यते भवद्भिरपि। अज्ञान समष्टुपहित चैतन्य अज्ञान समष्टेः अथवा अज्ञानस्य प्रयोजनं तु अस्ति एव। तर्हि प्रकृति अस्माभिरपि प्रकृतिरिति उच्यते। यथा भवद्भिरुच्यते अज्ञान समष्टुपहित चैतन्यस्य ईश्वर संज्ञा तस्मात् सृष्टिरिति, वयं कथयामः एवं पुरुष सन्निहित प्रकृतेः सृष्टिर्जायते, तत्र पुनः पुरुषस्य परिणामादि स्वीकारः अनपेक्षितः। एतदेव अस्माकं मतम्। इदानीं भवन्मते तावत् प्रकृतेः चेतना नास्ति इति कृत्वा प्रवृत्तिर्न स्यात् इति चेत् तदेव अस्माभिः उच्यते। तत्र पुरुषसन्निधानात् प्रकृतेः तादृशी प्रवृत्तिः सम्भवति। वैषम्यं भवति प्रकृतौ सत्वरजस्तमसाम्। कथं तद्भवति इति वर्णनाय अग्रिमकारिका उक्ता वत्स विवृद्धि निमित्तं क्षीरस्य यथा प्रवृत्तिरज्ञस्य। क्षीरं तत्र यदा वत्सः जातः, धेन्वाः वत्सः जातः, तदा धेनुः यदपि खादति तृणं जलादिकं, तस्य दुग्धरूपेण परिणामो भवति। तस्य प्रयोजनं वत्सस्य विवृद्धिः, वत्सस्य पालनम्। तत्र क्षीरम् अथवा दुग्धमपि न जानाति, तृणादिकमपि न जानाति, अज्ञं सर्वम् अचेतनं जडं, तथापि तेषां तद्रूपेण परिणामो भवति खलु। तत्र तु चेतनस्य अपेक्षा नास्ति। तथैव पुरुषस्य विमोक्ष निमित्तं प्रवृत्ति प्रधानस्य एवं किमर्थम् उच्यते इत्युक्ते, इदानीं यः चेतनः कामपि क्रियां करोति, तस्यां क्रियायां तस्य काचित् किञ्चित् चिन्तनमस्ति। तत् चिन्तनं किम् इत्युक्ते वैषम्यं वा नैर्घृण्यं वा इत्युक्ते तस्य किञ्चित् स्वार्थः अपेक्षितः, किमपि स्वकीय प्रयोजनसिद्धये करोति, अथवा अपरस्य सुखप्रदानाय करोति, अथवा अपरस्य दुःखोत्पादनाय करोति। कारुण्यं, वैषम्यं, नैर्घृण्यं किञ्चित् तु अपेक्षितं। पक्षपातादिकं तु भवत्येव तत्र यः अपि क्रियां करोति लोके। तथैव यदि भगवान् ईश्वरः अपि यदि सृष्टिकर्ता स्यात् तर्हि तस्यापि वैषम्यादिकम् अङ्गीकर्तव्यम्। किञ्चित् अभिलाष पुरस्सरम् ईश्वरः जगत् सृजति इति वक्तव्यम्। किन्तु ईश्वरः पूर्णकामः अस्ति, तस्य पुनः किमर्थं सृष्ट्यादौ प्रवृत्तिः स्यात्। जीवानां दुःखहानि स्यात् इति कामेन करोति इत्यपि वक्तुं न शक्यते। यथा सकृत् प्रलये जाते सर्वे प्रकृतिलीनाः, तदा सृष्टिरेव नास्ति इति कृत्वा कस्यापि दुःखमपि नास्ति, किञ्चित् भोग्यमपि नास्ति। तत्रैव ईश्वरः सृष्टिमपि समापयेत्। येन अग्रे
कस्यापि दुःखमेव न स्यात्, सृष्टिरेव नास्ति चेत् दुःखभोगादिकं नास्ति। अतः ईश्वरः प्रकृतिम् अधिष्ठाय सृजति इत्यादि न वक्तव्यम्। तर्हि कथं भवति तत्र इदानीम् अग्रिमकारिका उच्यते। एवञ्च प्रसंगतः इदमपि अस्माभिः विचारितमासीत्। तर्हि ईश्वरः अस्ति वा न वा इत्युक्ते ईश्वरः नास्ति इति न वदामः साक्षात्। तत्र द्विधा विचारः अस्माभिः कृतः आसीत्। ईश्वरः नास्ति इति न उच्यते। एकं तु उच्यते ईश्वरः अनुमानेन ज्ञातुं न शक्यते इति उच्यते। यथा नैयायिकादीनाम् अनुमानमस्ति क्षित्यङ्कुरादिकं सकर्तृकं कृतकत्वात् घटादिवत् इत्यादि अनुमानेन ईश्वरं साधयन्ति। तत्र अनुमाने असिद्धि दोषः अस्ति इत्युच्यते। अतः अनुमित्या ईश्वरस्य साधनं न शक्यं। तर्हि ईश्वरः अस्ति इत्यत्र किं प्रमाणं? तत्र उक्तमेव अस्माभिः पूर्वं दृष्टमनुमानम् आप्तवचनं च त्रिविधं प्रमाणम्। यत् प्रत्यक्षतः सिद्ध्यति तद्दृष्टम्, नास्ति चेत् अनुमानतः सिद्ध्यति। यत् प्रत्यक्षानुमानाभ्यामपि न सिद्ध्यति तत् परोक्षम् आगमात् सिद्धम् इति उक्तम्। अतः ईश्वरः अस्ति इति तस्य प्रमाणम् अपेक्षितं चेत् तत्र श्रुतिरेव प्रमाणभूता भवति। तद्रीत्या ईश्वरः अस्ति इति उच्यताम्। एतदपि कुत्रापि ग्रन्थादिषु लिखितं वा न वा इति पृच्छ्यते चेत् तथा स्पष्टतया वर्णनं तथा किमपि नास्ति। अत एव अर्वाचीनानां तु अस्मिन् विषये विप्रतिपत्तिः वर्तते, नाम विवादाः सन्ति। केचन वदन्ति सांख्ये ईश्वरः न अङ्गीक्रियते, केचन वदन्ति अङ्गीक्रियते। किन्तु यथा पूर्वम् अस्माभिः उक्तमासीत्, विचारितमासीत्, सांख्यं तावत् सम्पूर्ण महाभारते पुराणे सर्वत्र सांख्यस्य विस्तृत चर्चा उपलभ्यते। सांख्यस्य चर्चा नाम सांख्यदर्शनम् अस्ति इति चर्चा न, सांख्यदर्शनस्य तत्त्वं, सांख्यदर्शनस्य सिद्धान्ताः बहुत्र वर्णिताः सन्ति। सर्वेषु प्रायः पुराणेषु, विशेषतः भागवते तु कपिलोपदेशस्य भिन्नं प्रकरणमेव अस्ति। महाभारते जनक-याज्ञवल्क्य संवादः, वसिष्ठ-याज्ञवल्क्य संवादः, वसिष्ठ-जनक संवादः, जनक-सुलभा संवादः, एवं बहुत्र आसुरिः आसुरेः वर्णनादिकं सर्वम्। एवञ्च बहुत्र एतादृश संवादस्थलेषु अन्यत्रापि विष्णुपुराणादिषु अपि एतादृशानि तत्त्वानि, सांख्योक्तानि तत्त्वानि भृशमालोच्यन्ते। तत्र सर्वत्र ईश्वरः तु स्वीकृत एव। अतः साक्षात् दर्शन प्रतिपादकं यद् ग्रन्थः, ये ग्रन्थाः सन्ति तत्र साक्षात् ईश्वर विषयक विचारः नास्ति, योगसूत्रे अस्ति। अतः योगसूत्रं तु प्रायोगिक अंशान् आदाय आलोचयति। कथं मोक्षः प्राप्तव्यः, तस्य उपायाः नाम इदानीं निदिध्यासनस्य, मुख्यतः निदिध्यासनस्य उपायाः एव अत्यन्तं विस्तरेण तत्र चर्चिताः सन्ति। श्रवणं मननं तस्य पुनः उपायः तु
उपायः इति वक्तव्यं नास्ति, तत् स्वयं कर्तव्यं। तो निदिध्यासनस्य उपायादिकं यदस्ति अष्टांग योगादिकं तत्सर्वं योगसूत्रे उक्तं। तत् प्रसंगेन ईश्वर प्रणिधानस्यापि प्रसंगः आगतः। ईश्वर प्रणिधान मात्रेण वासना कर्म विपाकाशयादीनां नाशोऽपि शक्यः इति तत्प्रसंगे ईश्वरस्य वर्णनं कृतं। सांख्यस्य ये ग्रन्थाः सन्ति तत्र अनपेक्षितत्वाद् ईश्वर तत्त्वस्य चर्चा न अभिहिता इति केचन मन्यन्ते। केचन अर्वाचीनाः वदन्ति न, यतः एवं सांख्यस्य ये दर्शनग्रन्थाः सन्ति, विशेषतः दर्शनग्रन्थानां विषये अस्माभिः आरंभे चर्चापि कृता आसीत्। कारिका अस्ति, कारिकायाः टीकाः सन्ति, नाम प्राचीनटीकाः एव, युक्तिदीपिका, तत्त्वकौमुदी, अपि च माठरवृत्तिः, जयमंगला, गौडपादभाष्यम्, एतेषु कुत्रापि प्रायः ईश्वरविषये चर्चा न दृश्यते। तत्त्वकौमुद्यां तु एतावद् यदस्माभिरुक्तम् ईश्वराधिष्ठिता प्रकृतिः न सृजति तावदेव आलोचितं। तत्र साक्षात् न उक्तम् ईश्वरो नास्ति इति, तत्रापि नोक्तम्। माठरवृत्त्यादिषु इयं चर्चा एव नागता। जयमंगलायामपि नास्ति, युक्तिदीपिकायामपि नास्ति, गौडपादभाष्येपि नास्ति। अयं विशेषः। अन्यथा अत्र तु ईश्वरो नास्ति इति महता कण्ठघोषेण उद्घोष एव स्यात्। यथा तत्त्वकौमुद्याम् एकत्र उक्तमस्ति कालः इति पदार्थ एव नास्ति, तथैव अत्र महता कण्ठघोषेण वदेयुः आचार्याः ईश्वरः नास्ति इति, तथा न वदन्ति। अपि च अन्यानि यानि टीका अन्ये ये ग्रन्थाः सन्ति तत्र मुख्य आधारभूत ग्रन्थो भवति विज्ञानभिक्षुणा संकलितः यः सांख्य सूत्र ग्रन्थः पंचशिखाचार्येण प्रणीतः इति उच्यते। कपिलाचार्येण प्रणीतः इत्यपि केचन वदन्ति, किन्तु सामान्यतः यद् परम्परायां प्रचलितमस्ति तद् उक्तं खलु, कपिलः आसुरये दत्तवान्, आसुरिः पंचशिखाय दत्तवान्, पंचशिखेन बहुधा कृतं तन्तं, तत् षष्टितन्त्रग्रन्थः, तत्रैव सूत्रादिकं तेनैव विरचितम् इति उच्यते। तस्य सूत्रस्य कालार्कभक्षितम् इति आरम्भे अस्माभिः चर्चितमासीत्। कालेन विलुप्तं तस्य संकलनं कृतवान् विज्ञानभिक्षुः। तदादाय पुनः अग्रे अनिरुद्धवृत्तिः इत्यादि वृत्तिग्रन्थाः, भाष्यग्रन्थाः, तत्त्वसमाससूत्रम् इत्यपि कश्चित् प्राचीनग्रन्थः, तस्य पुनः बह्व्यः टीकाः एवं सर्वं लभ्यते। एवं सर्वत्र एतासु टीकासु कुत्रापि साक्षात् कोऽपि महता कण्ठघोषेण ईश्वरो नास्ति इति न वदति। ईश्वरानुमानम् असिद्धम् इति वदति, ईश्वरः प्रकृतिमादाय सृजति इत्यस्य वादस्य विरोधं कुर्वन्ति। ईश्वरो नास्ति इति कोऽपि न वदति। एतदेकं वाक्यं किमर्थं न उक्तम्? अतः अर्वाचीनानाम् उभयथा मतिः। केचन वदन्ति ईश्वरो नास्ति इति सांख्याचार्याणां मतं नास्ति, केचन वदन्ति ईश्वरः, यतः ईश्वरस्य प्रतिपादनं न कृतं तस्मात् ईश्वरो नास्ति इत्येव सांख्याचार्याणां मतम्। तत्र इदानीम् अस्माभिः स्वरुच्यनुगुणं निर्णयः कर्तव्यः। मम तु भाति एवं, यतः सांख्या योग तत्त्वे तत् स्वीकृतम्, अपि च आचार्याः कुत्रापि ईश्वरो नास्ति इति न वदति, केवलं तस्य सृष्टिस्थितिलयकर्तृत्वं न अङ्गीकुर्वन्ति, अपि च तस्य अनुमानेन ज्ञानं न संभवति इति वदन्ति। अतः तावता एव ईश्वरः क्लेशकर्म विपाकाशयैरपरामृष्टपुरुषविशेषः इति यत् योगसूत्रकारेण यादृशस्य ईश्वरस्य कल्पना अस्माकं पुरतः प्रस्तुता, तादृश ईश्वरः अस्ति इत्येव अङ्गीकर्तव्यम्। किन्तु स्वतन्त्रतया सर्वे कल्पयितुं शक्नुवन्ति। अतः यतः ग्रन्थे साक्षात् किमपि न उक्तं, कल्पनायाः अवकाशस्तु वर्तते। एवञ्च
प्रकृतिरेव सृजति प्रकृतिकृतः प्रकृतिकृता इयं सृष्टिः प्रकृतिकृतः अयं सर्गः इति चेत् तस्य जडस्य प्रवृत्ति कथम इत्यत्र वत्स विवृद्धि निमित्तम इति दृष्टान्तः प्रदत्तः। तत्र स्वार्थ इव परार्थ आरम्भः इत्यपि उक्तम्। इदानीं तस्यैव किञ्चित् वर्णनं करोति, वदति औत्सुक्य विनिवृत्त्यर्थं यथा क्रियासु प्रवर्तते लोकः पुरुषस्य विमोक्षार्थं प्रवर्तते तद्वद् अव्यक्तम्। यथा कश्चित् पुरुषः लोके सामान्यतः औत्सुक्य उत्सुकतायाः निवृत्त्यर्थं क्रियासु प्रवर्तते तद्वदेव पुरुषस्य विमोक्षार्थं अव्यक्तस्य प्रधानस्य प्रवृत्तिः। फलप्राप्तुम अभिलषन् कश्चित् कुत्रचित् क्रियायां प्रवर्तते। फलप्राप्ति संपन्ना चेत् पुनः क्रियायां न प्रवर्तते, इच्छा निवृत्ता चेत् पुनः न प्रवर्तते। एवंच पुरुषार्थः पुरुषस्य भोग संपन्नश्चेत् पुरुषः तु न प्रवर्तते, तत्तु सत्यम्। प्रकृतिस्तु प्रधानन्तु जडं, तस्य कथं निवृत्तिः? प्रधानस्य निवृत्तिः कथं भवति? अतः तदिदानीं वदति रंगस्य दर्शयित्वा निवर्तते नर्तकी यथा नृत्यात् पुरुषस्य तथात्मानं प्रकाश्य निवर्तते प्रकृतिः। यथा काचित् नर्तकी रंगं प्रविश्य प्रेक्षकाणां दर्शनाय नृत्यं प्रदर्शयति। यदा प्रेक्षकाणां दर्शनं समाप्तं तदा नृत्यात् निवर्तते। तथा प्रकृतिरपि पुरुषस्य भोगार्थं पुरुषस्य पुरतः उपस्थाय आत्मानं प्रकाश्य पुरुषस्य भोग समाप्तौ निवर्तते। यदा पुरुषः इतः परं न पश्यामि, इतः परं न उपभुञ्जे इति यदा पुरुषः निश्चिनोति तदा निवर्तते। अत्र रंगस्य दर्शयित्वा इत्युक्तं खलु। रंगस्य दर्शयित्वा इति वा रंगाय दर्शयित्वा इति वा वक्तव्यं। वस्तुतः रंगस्य दर्शयित्वा नाम रंगस्य रंगाय दर्शयित्वा इत्येव वक्तव्यमासीत्। अत्र सामान्यतया षष्ठी विभक्तिः वर्तते अथवा चतुर्थी अर्थे षष्ठी अस्ति इति वा वक्तव्यम्। रंग संबंधी दर्शनम इत्येवं बोधः भवेत् तत्र, किन्तु रंगस्य दर्शयित्वा नाम रंगाय दर्शयित्वा इति अर्थः तथा स्वीक्रियते।
किन्तु अत्रापि काचित् समस्या वर्तते। समस्या इयमस्ति, इदानीं नर्तकी रंगाय नृत्यं दर्शयति, तस्य किंचित पुरुषाः मम नृत्यं पश्यतु इति तस्याः प्रवृत्तिश्चेदपि दर्शनेन संतृप्ताः पुरुषाः, दर्शनेन संतृप्ताः प्रेक्षकाः धनादिकं दद्युः इत्यपेक्षापि नर्तक्याः भवत्येव। इत्युक्ते केवलं प्रेक्षकाः मम नृत्यं पश्यतु इति एतावन् मात्रं प्रवृत्ति कारणं नास्ति। प्रेक्षकाः किंचित् प्रदद्युः इत्यपि अस्ति। इत्युक्ते केवलं परार्थ एव स्वार्थः नास्ति, स्वार्थोऽपि कश्चित् वर्तते। इदानीं दृष्टान्तः यथा भवता उक्तः तद्रीत्या तर्हि प्रकृतेः पुरुषस्य विमोक्षः एव प्रयोजनं, परार्थ एव स्वार्थः इति यदुक्तं तत्र अयं दृष्टान्तस्तु न संगच्छते खलु। तर्हि प्रकृतेः अपि किञ्चित् प्रयोजनं कल्पनीयं, किञ्चित् वक्तव्यम्। अतः इदानीं ततः परतर कारिकां वदति, षष्टितमी कारिका। नानाविधैरुपायैरुपकारिण्यनुपकारिणः पुंसः गुणवत्यगुणस्य सतस्तस्यार्थम् अपार्थकं चरति। इदानीं कश्चित् उपकारी पुरुषः सः अपरस्य उपकारं स्वार्थम् अविहाय करोति। अत्यन्तं गुणवान् सद्गुण विशिष्टः पुरुषः सः अपरस्य उपकारं करोति। स जानाति अस्य उपकारस्य प्रत्युपकारः मया न लभ्यते। एवञ्च प्रत्युपकाराकांक्षां विना एव उपकारं सः करोति। तद्वत् यथा कश्चित् गुणवान् उपकारी प्रत्युपकाराकांक्षां विना एव गुणहीनस्य कस्यचित् उपकारं करोति, तद्वत् इयं प्रकृतिः पुरुषस्य उपकारं करोति। अतः तस्याः प्रकृतेः पुनः अन्यत् किमपि प्राप्तव्यम् इति तु नास्ति। अत्र कौमुदीकाराः सम्यक् अत्र एकं शब्दं प्रयुङ्क्ते। कौमुदीकारः वदति इयं प्रकृतिस्तपस्विनी गुणवती उपकारिणी अपि अनुपकारिणी निर्गुणेऽपि पुरुषे व्यर्थ परिश्रमा इति पुरुषार्थमेव यतते न स्वार्थ स्वार्थम्। इयं प्रकृतिः तपस्विनी, अत्यन्तं तपस्विनी इति शब्दस्य वराकी नाम अत्यन्तं किं वक्तव्यम्, अतीव दुर्दशाग्रस्ता इति वा किञ्चित् वक्तव्यम्, अथवा तपस्विनी नाम तपस्यामेव आचरति सा, तस्याः प्राप्तव्यं किमपि नास्ति। सा गुणवती उपकारिणी अनुपकारिणी निर्गुणे पुरुषे व्यर्थ परिश्रमा, तस्याः परिश्रमस्य व्यर्थ वैयर्थ्यं नाम आत्मनः कृते किमपि तस्य न संभवति।
यत् सम्भवति निर्गुणस्य पुरुषस्य। अतः पुरुषार्थमेव सा यतते, स्वार्थाय न यतते। प्रत्युपकाराकांक्षां विना एव पुरुषस्य उपकरोति। तर्हि इदानीं पुनः प्रश्नः भवति, नर्तकी रंगे सकृद नृत्यं दर्शयित्वा निवर्तते, पुनरपि कस्यचन प्रेक्षकस्य अथवा केषाञ्चन प्रेक्षकाणां यदि नृत्यदर्शन अभिलाषः स्यात्, औत्सुक्यं स्यात्, तर्हि पुनरपि नृत्यं करोति खलु। एकस्मिन् दिने एव सर्वं शो समाप्तम् इति नास्ति, अग्रिमदिने पुनः भवति। तत्र एतेषु प्रेक्षकेषु अन्यः नागच्छेत् इत्यपि नास्ति, आगन्तुं शक्नोति। एवञ्च यथा प्रेक्षकाणां कौतूहलवशात् प्रकृतिः सकृत् निवृत्तापि पुनः प्रवर्तते, तथैव सकृत् पुरुषाय आत्मानं प्रकाश्य निवृत्ता प्रकृतिः तस्य पुरुषस्य पुनः भोगाय पुनः प्रवर्तेत। एवञ्च मोक्षः इति यद्भवता उच्यते, यदा भोगः समाप्तः ततः परं पुरुषस्य एवं मोक्षः कैवल्यं तस्य पुनः प्रकृतिः तस्य न उपतिष्ठते। एतत्तु न संगच्छते पुनः। तर्हि तस्य सकृत भुक्तभोगा अपि पुनरपि भोगेच्छायां सत्यां पुनः तस्य पुरुषस्य बन्धनं स्यात्। तत्र कथं वक्तव्यम्? अतः अत्र ईश्वर कृष्णस्य कारिका एव विचित्रा अस्ति। स वदति, प्रकृते सुकुमारतरं न किंचिदस्ति इति मे मतिर्भवति, या दृष्टास्मि इति पुनः न दर्शनमुपैति पुरुषस्य। प्रकृत्यपेक्षया अधिक सुकुमारता नाम अत्र पेलवता, कोमलता अथवा लज्जालुता इति वक्तव्यम्। प्रकृत्यपेक्षया अधिक लज्जा विशिष्टा किंचिदपि नास्ति, सा सकृद्दृष्टा पुनरपि पुरुषस्य पुरस्तात् न उपतिष्ठते। अत्र सांख्य कारिकाकारः वदति, ईश्वरकृष्णपादाः वदन्ति, प्रकृतेः सुकुमारतरं किंचित् नास्ति इति मम मतिः। एतदेव अत्र वक्तव्यम्। प्रकृतिः सकृत् निवृत्ता चेत्, एकस्य पुरुषस्य सकृत् भोगेच्छा समाप्ता, भोगः समाप्तः, सकृत् ततः निवृत्ता चेत् पुनः तस्य पुरस्तात् प्रकृतिः नैव उपतिष्ठते। तत् प्रकृतेः वैशिष्ट्यं, तस्य सुकुमारत्वं, तस्य पेलवत्वं, तस्य लज्जालुत्वं। एतदेवमेव अस्ति, स्वभावतः एव तथा अस्ति।
पुरुषस्यापि सकृत् प्रकृतिर्दृष्टा चेत् पुनः दर्शनाभिलाषोऽपि न भवति। एवञ्च एतदपि अत्र वक्तव्यम्, यः पूर्वपक्षी अत्र संशयम् उपस्थापयति सोऽपि वदति सकृद् निवृत्ता नृत्यं दर्शयित्वा सकृद् निवृत्ता पुनरपि नृत्ये प्रवर्तते इति सत्यं, किन्तु यः प्रेक्षकः उत्सुकः अस्ति तस्य प्रेक्षकस्य कृते एव करोति खलु। इदानीं यस्य व्यक्ताव्यक्तज्ञ विज्ञानं जातं तस्य औत्सुक्यमेव न भविष्यति खलु। अतः पुनः तस्य प्रकृतेः नृत्यमपि अनपेक्षितम्। अतः अत्र साक्षात् दृष्टान्त दार्ष्टान्तिकस्य मेलनमपि नास्ति। यदि कस्यचन भोगेच्छा अवशिष्टा अस्ति तर्हि तावत्पर्यन्तं प्रकृतिः तत्र प्रवर्तते एव, तस्य तत् प्रकृत्या बद्धः। इदानीम् एतावत् यदुक्तं ततः परं वास्तविकः अन्यः कश्चित् प्रश्नः उपतिष्ठते। इदानीम् एतावत् पर्यन्तं पुरुषः नित्यशुद्ध बुद्धमुक्त स्वभावः, चेतनः, अकर्ता, मध्यस्थः, द्रष्टा, एतत् सर्वम् उक्तं खलु। पुरुषः गुणरहितः, निस्त्रैगुण्यः, परिणामरहितः, कूटस्थ नित्यः, तस्य मोक्षः भवति इति उच्यते। कथं तस्य मोक्षः? कथं वा तस्य बन्धनम्? इदानीं यदि उच्यते एवं क्लेशकर्म विपाक आशयैः बन्धनं संजायते, तर्हि क्लेशकर्म विपाकाशयादिभिः यस्य बन्धनं संभवति सः अपरिणामी नित्यशुद्ध बुद्धमुक्तः इति कथम् उच्यते? एवञ्च यदि नित्यशुद्ध बुद्धमुक्त स्वभावस्य पुरुषस्य क्लेशकर्मादिभिः बन्धनं न स्यात् तर्हि मुक्तिर्वा कथम् उच्यते? एवञ्च पुरुषस्य अपरिणामी अगुण स्वभावत्वेन तस्य बन्धनमेव न संभवति। तस्य बन्धनमेव यदि न संभवति तस्य मोक्षोऽपि न संभवति। तस्य मोक्षोऽपि न संभवति चेत् पुरुष विमोक्षार्थं प्रकृतिः प्रवर्तते इति यदुक्तं तस्य का गतिः? पुरुषस्य तो बन्धनमेव न भवति, तस्य मोक्षः कथम् उच्यते? एवञ्च इतः पूर्वं यदपि उक्तं पुरुषस्य प्रतिपुरुष विमोक्षार्थं स्वार्थैव परार्थ आरम्भः इति कारिका उक्ता। प्रत्येकं पुरुषस्य विमोक्षः एव प्रकृतेः स्वार्थः इति उक्तं खलु। परार्थ एव स्वार्थः इति एतद् वचनमेव अप्रतिष्ठम्। कुतः एतद् वचनम् अप्रतिष्ठम्? यतः पुरुषस्य मोक्ष एव न संभवति। मोक्षः कुतः न संभवति? बन्धनमेव न संभवति इत्यतः मोक्षः न संभवति।
एवं पूर्व पक्षिणः आशंकां दूरीकर्तुं द्विषष्टितमी कारिका इयम् उच्यते। तस्मान् न बध्यते धा न मुच्यते नापि संसरति कश्चित्। संसरति बध्यते मुच्यते च नानाश्रया प्रकृतिरेव। प्रकृतिरेव मुच्यते बध्यते संसरति च। न कश्चित् पुरुषः बध्यते संसरति मुच्यते वा। नानाश्रया प्रकृतिरेव बध्यते संसरति मुच्यते च। तर्हि कथं पुरुषः मुच्यते इति उच्यते? प्रकृतिगत बंधन संसरण मोक्षादीनां पुरुषे उपचारः। सैनिकानां जयपराजयौ सेनापतौ उपचर्येते राजनी उपचर्येते तद्वत्। भोगापवर्गादिकं सर्वमपि प्रकृतिगतं व्यक्ताव्यक्तज्ञ विज्ञानाभावात् पुरुषस्य पुरुषे आरोप्यन्ते। यथा इदानीं सैनिकानां जयपराजयौ स्वामिनी राजनी उपचर्येते तद्वत् किमर्थं स्वस्वामी भाव संबंधः वर्तते राज्ञा सैनिकानां। तद्वदेव पुरुष बुद्ध्योः स्वस्वामी भाव संबंधो वर्तते। पुरुषः ममैषा बुद्धिः ममकारः अहंकारः तत्र वर्तते। अतः पुरुषः मुच्यते बध्यते इति वा व्यवहारः। एवंच एतद् यद् बन्धनमुच्यते प्रकृतेः तद् बन्धनं कीदृशम्? अतः अग्रिमकारिकायां वदति रूपैः सप्तभिरेव बध्नात्यात्मानम् आत्मना प्रकृति सैव च पुरुषस्यार्थं प्रति विमोचयत्येकरूपेण इति। सप्तभिः रूपैः आत्मना आत्मानं प्रकृतिः बध्नाति सैव प्रकृतिः पुरुषस्य अर्थं प्रति विमोचयति। सप्तभिः रूपैः बध्नाति इत्युक्ते
इदानीं बुद्धिधर्माः उक्ताः खलु। धर्मः अधर्मः, ज्ञानम् अज्ञानं, वैराग्यम् अवैराग्यम्, ऐश्वर्यम् अनैश्वर्यम्। ज्ञान व्यतिरिक्तं, ज्ञान व्यतिरिक्ताः ये सप्त वर्तन्ते, तैः सप्तभिः भावैः, सप्तभिः रूपैः इत्युक्ते सप्तभिः भावैः प्रकृतिः आत्मना आत्मानं बध्नाति। एक रूपेण पुरुषार्थं प्रति विमोचयति। एक रूपेण इत्युक्ते ज्ञान रूपेण, नाम ज्ञान ज्ञानाख्य भावेन स्वयमेव विमोचयति। एवञ्च प्रकृति पुरुषयोः यादृशः सम्बन्धः कल्प्यते, तस्य एतावता विस्तरेण विचारः उपस्थापितः अस्ति। इतः परम् एतादृशस्य तत्त्वज्ञानस्य फलादिकं वर्ण्यते। वयं प्रायः कारिका कारिका ग्रन्थस्य अंतिम भागं प्रति, उपान्तिम भागं प्रति आगता स्मः। एतावता 63 कारिकाः अस्माभिः अवलोकिताः। इतः परं यदस्ति तत्तु व्यक्ताव्यक्तज्ञ विज्ञानस्य फलं कथम इत्यादि उच्यते, कैवल्यस्य स्वरूपम उच्यते, पुरुषस्य गतिः का भवति, प्रकृतेः नाम यदा कस्यचन पुरुषस्य मुक्तिर्भवति तदा तेन पुरुषेण सह प्रकृतेः कीदृशः पुनः सम्बन्धः इति वक्तुं न शक्यते। कथं तयोर्मध्ये सम्बन्धस्य छेदः इत्येव तत् कथं भवति। शरीर धारणम् इत्युक्ते यस्य ज्ञानम् उत्पन्नं तस्य कीदृशी गतिः, स साक्षादेव मरणं प्राप्नोति वा, कैवल्यं कीदृशं भवति। एतत् सर्वम् उक्त्वा अग्रे अस्य ग्रन्थस्य किञ्चित् वर्णनं, अस्य ग्रन्थस्य उपादेयता का, कुतः एतत् ज्ञानं सर्वं प्राप्तं, परंपरा, एतत् सर्वम् अग्रे वदिष्यति। वयं प्रायः उपान्तिम भागम् उपस्थिताः। वर्गस्यापि अंतिमः कालः समागच्छति, केवलम् इतोपि दिनत्रयम् अवशिष्यते। इदानीम् अद्य अत्र वयं
समापयामः। यदि कस्यापि किमपि प्रष्टव्यमस्ति तर्हि प्रष्टुं शक्यते। अपि च भवतां कृते प्रश्नाः दत्ताः आसन्, तेषां प्रश्नानामपि उत्तराणि केचन तु प्रेषितवन्तः, केचन ये न प्रेषितवन्तः तेपि यथाशक्ति यथाशीघ्रं विलिख्य प्रेषयन्तु। अपि च प्रसङ्गतः इदानीम् इतोपि यद्यपि अयं विषयः विस्तरेण चर्चितः एव मया ईश्वरस्य अस्तित्वादि विषये, तो तत्र यथा मया उक्तं प्रायः टीकाकाराणामपि बहु विचारः अत्र नास्ति। तत्त्वकौमुदीकाराणाम् अभिमतादिकं सर्वं मया उक्तमस्ति। युक्तयः तेन काः युक्तयः प्रदृष्टाः तत्सर्वमपि उक्तमस्ति। माठरवृत्तिकारः इदानीम् अद्य या कारिका काचित् कारिका अस्माभिः पठिता, प्रकृतेः सुकुमारतरं न किञ्चिदस्ति इति, प्रकृतेः सुकुमारता, तत्र तस्याः कारिकायाः व्याख्यानावसरे माठरवृत्तिकारः ईश्वरस्य जगत्कर्तृत्व विषयकं विचारम् उपस्थापयति। यथा इदानीं पूर्वम् अस्माभिः सत्कार्यवाद प्रसंगे तत्त्वकौमुदी ग्रन्थस्य पंक्तिशः पाठः कृतः आसीत्, तथैव अस्यापि अंशस्य पंक्तिशः किञ्चित् पाठं कुर्मः। तेन अस्माकम् अस्य वर्गस्य यदा घोषणम् उद्घोषणमासीत् तदापि इदमेव उक्तमासीत् यत् सांख्यकारिकायाः अध्ययनमेव भवति, किन्तु विविधटीकानामपि तत्र चर्चा भवति। अहं यथाशक्ति तद् वचनम् अनुसृत्य भिन्न भिन्न टीकानां विषयाः मया अत्र उपस्थापिताः। यद्यपि साक्षात् टीकानां नामादि पुरस्सरं न उक्तं, किन्तु प्रायः सर्वासां कारिकाणामपि गौडपादभाष्ये, माठरवृत्तौ, तत्त्वकौमुद्यास्तु अवश्यमेव सामान्यतः ये विषयाः चर्चिताः, जयमंगला शंकराचार्य विरचित जयमंगला टीकायाः अपि चर्चा कृता वर्तते। नाम तत्रत्याः विषयाः मया सामान्यतः उपस्थापिताः सन्ति। अतः सर्वेषां पंक्तिशः पाठः अपि न शक्यः, किन्तु केवलम् अस्याः कारिकायाः माठरवृत्तौ किञ्चित् विशिष्टम्, अपि च अन्यत्रापि माठरवृत्तौ किञ्चित् विशिष्टं व्याख्यानादिकम् आसीत्, तत्सर्वमपि मया उक्तम्। अतः अस्याः तत्र ईश्वरविषयकविचारः अत्र विशिष्टतया अस्ति इति कृत्वा अस्य अंशस्य केवलं तस्याः एकस्याः कारिकायाः माठरटीकायाः अपि चर्चाम् आदौ यथा अस्माकं ग्रन्थस्य समाप्तिर्भवति ततः परं यदि समयः स्यात्, समयः भविष्यति इति मन्ये, तस्य वयं दर्शनं करिष्यामः। अपि च इदानीं यदि भवतां किमपि प्रष्टव्यमस्ति भवन्तः पृच्छन्तु। एवं तर्हि अत्र समापयामः। ओम शांति शांति शांति। हरि ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु।
संस्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते